अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः। कृपाः परशुरामश्च सप्तैते चिरञ्जीविनः। सप्तैतान् संस्मरे नित्यं मार्कण्डेयमथाष्टमम्। जीवेद्वर्षशतं सोऽपि सर्वव्याधिविवर्जितः। अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः। कृपाः परशुरामश्च सप्तैते चिरञ्जीविनः। सप्तैतान्।